कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्श क्षमस्व मे। ब्रह्मा मुरारी पुरन्तकारी भानु शशि भूमिसुता बुधश्च गुरुश्च शुक्र शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातं। सनतकुमारः सनकसनन्दनः सनातनव्यसुरीलिङ्गश्च सप्तसुराः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातं। सप्तार्णवः सप्तकुलाकुलाश्च सप्तर्षवायुदिपवनानि सप्त भूरादिकृत्य भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातं। पृथिवी सुगन्धा सरसास्ताप स्पर्शी च वायु जलनंस तेज नभस शब्द महतासैव कुर्वन्तु सर्वे